समाहिता विराजत पुरुषा सदा तोत्यर्चत पाश्चात् भूमि मदोपरः यत्पुरुषेण विषादेव यज्ञमतन्वता वसन्त ग्रीष्मयुग्मा शरद्रविः सप्तास्यासन् परिदयः त्रिसप्तसमिदः कृताः देवायतज्ञं तन्वानपद्मं पुरुषं पदं तं यज्ञं बहिर्षि मोक्षं पुरुषं जातमकृतः तेन देवाय सन्ध्या सद्या ऋषयच्चे तस्मात् यज्ञः सर्वदा सम्प्रतं पुरुषं पशुचक्रे वायुनारण्यान् क्रामच्चे तस्मात् यज्ञः सर्वदा ऋजः सामान्य जग्निरे चन्द्राङ्गिञ्च जग्निरे तस्मात् जायत तस्मादस्वाजन्ते केशवगावोह जग्निरे तस्मात् जाता जावेत् पुरुषं व्यदुः कथिताव्या कल्पयन् मुखं किमस्य कौबाहु कावरुपादा उच्यते ब्रह्मण्यो समुखं सेद्बाहो राजन्यः कृतः उरो तद्यस्य स्वैस्यः पद्भाग्यं शूद्रो अजायत चन्द्रमा मनुषो जातः चक्षुः सूर्यो जायत मुखादिञ्च प्राणद्वायुरजायत नाभ्यान्तरिक्षं शीर्षोऽध्यो संवर्तला पद्भ्यां विविधस्तोत्रा तदा लोकाङ्गमकल्पयन् वेदाहमेदं पुरुषं महान्त्यं आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचिद्विरामानि कृत्वा वदन्यदास्ते दाता पुरस्ताद्यामुदा जहार सक्र प्रविद्वां प्रजसहस्रः तमेवं विद्वान् अमृतैवते नान्यः पन्थाय न विद्यते यज्ञेन यज्ञमयदेव कर्माणि कृतवान्यासन् ते अनागमं महिमानश्चन्ते पूर्वे सद्या सन्ति देवाः अभ्यः सम्भूता पृथिवी रसा च विश्वकर्मणा समवर्तताति तस्य त्वष्टद्विदध्रुवमेतत् पुरुषस्य समाजानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृतैव तेनान्यः पन्थाय न विद्यते अयनाय प्रजापतिश्चरितगर्भयन्ताजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचिना पदमिच्छन्ति वेदः ये देवेभ्यो आदपति देवानां पुरोहिता पूर्वो ये देवेभ्यो जातः नमो रुचाय ब्रह्मये रुचं ब्रह्मं जनयन्ता देव अग्रे तदब्रह्मण्य स्वयं ब्रह्मणो विद्या तस्य देवासन्वचे ऋच्यते लक्ष्मी च पद्मोहाराते पार्श्वे नक्षत्रं रूपं नस्मिन्यो व्यातम् इष्टं मनीषाना अमुन्मनीषाना सर्वं मनीषा तच्चं योरा वृणीमहे गां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मी जातवेदोपमावः तमावाह जयतवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वामृतमद्या अस्ति नादप्रबोधिनीं श्रियं देवीमुपह्वे श्रीमादेवीर्जुदतां कास्मोस्मितां हिरण्यप्राकारमाद्वां जलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वे श्रियं चन्द्रां प्रभासं यशुतां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां वृणे आदित्यवर्णे तपसो जिजातो वनस्पतिस्तवृक्षोऽधिबिल्वातस्य फलानि सप्तान् तन्तुमयान्तराच्च बाह्यलक्ष्मीः उपैतमां देवसखा कीर्तिचा मणिना सह प्रादुर्भूतेऽस्मि राष्ट्रेऽस्मि कीर्तिं वृद्धिं ददातु मे श्रुत्पिपासामलं ज्येष्ठमलक्ष्मीर्नासेमभूतिं समृद्धिं च सर्वान्वित मे गृहा गन्धद्वारां दुरादक्षां नित्यपुष्टाकरीषुसर्वभूतानां तामिहो बहवे श्रियं मनसः काममाकुतिं वाचः सत्यमसि मयि पशूनां रूपमण्यस्य मयि श्रीः श्रितं सा कर्दमेना प्रजाभूता मयि संभव कर्दमा श्रियं वासमे कुले मातरं पद्ममालिने आपः सृजन्त चिग्धाने चिक्ले तव समे गृहाणि च देवीं मातरं श्रियं वासमे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्मानि चन्द्रां हिरण्मयं लक्ष्मे जातवेदो ममावह तार्द्रां यः करीं निष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मी जातवेदो ममावह तां मावाह जातवेदलक्ष्मीमर्पगामिनी यस्यां हिरण्यं प्रभुतं गावो दशस्वन्विद्यं पुरुषानहं यस्सुचिः प्रयतो भूत्वा सुहृयाद्वाज्यमन्वहं श्रियः पञ्चदशं श्रीकामः सततं जपे आनन्दकर्दमचैव चिक्लितविस्तृता ऋषयः ते त्रयः पुत्रा स्वयं श्रीदेवी देवता पद्मासने पद्मभूरो पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षी येन सौख्यं लवाम्यहम् अस्वदायी गोदायी धनदायी महाधने धनं मेषु सुतां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यम् अस्य अश्वादिगवे रतं प्रजानां भवसि माताम् आयुष्मन्तं करोतु मां सद्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरे चन्द्रसूर्याग्ने सर्वाभां श्रीमहालक्ष्मी उपास्मे धनमग्निर्धनर्वायुर्धनं सूर्यो धनं वसो धनमिन्द्रो बृहस्पति वरुणं धनमस्तुते वैनते सोमं पिबा सोमं पिबतु पुत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिना न क्रोधो न तमाश्चर्यं न लोभो न सुभामते भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपे सदा पश्यन्तु ते विभावरे दिवो अभ्रस्य विद्युतारो रोहन्तु सर्वबीजान्यहाम्य ब्रह्मद्विषोजहि पद्मप्रिये पद्मिनी पद्मस्ते पद्मालये पद्मोदराय विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्निधस्व
यासा पद्मासनसकुलकटितटे पद्मपत्रायताक्षी गम्भीरवर्तनाभिस्तनपर नवस्तुभ्रवस्तोत्तरीय लक्ष्मी दिव्यैर्गजेन्द्रमणिगणकसिद्धा स्नापिता हेमकुम्भै नित्यं सपद्मास्तामवसु वसतु गृहे सर्वमङ्गलयुक्ता लक्ष्मी क्षीरसमुद्रा समरातीयतो निदहाते सनपर्षदति दुर्गानि विश्वानावेव सिन्धुं दुरितादग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनी कर्मफलेषु जुष्टां दुर्गादेवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वां पारयो नव्यो अस्मात् स्वस्ति विरति दुर्गानि विश्वा पूजा पृथिवी बहुलानवुर्वी भवातो गायतनयाय संयोः विश्वानिनो दुर्गः जातवेदसिन्धुन्ननावदुरितातिपर्षे अग्ने अत्रिवन्मनसा गृणारो अस्माकं बोध्यविता तनूनां पृतनाजितगं सहमानमुग्रमग्निगुं भुवेम परमसदस्सा तनपर्षदति दुर्गानि विश्वा क्षामद्देवोऽतिदुरितादग्निः प्रत्नोषिकविद्यो अध्वरेषु सना च होता नव्यस्य सत्से स्वाञ्चाग्ने तनुवं प्रिप्यायस्व समेतु ते विश्वत सोमरुष्ण्यं भवावाद्यस्य संगते तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् भवानी शङ्करस्वामी देवताभ्यो नमः क्षीरेण स्नपयामि दधिक्रावण्णो अकारिशं जिष्णोरस्वस्य वजिनः सुरभिनो मुखाकरत्पणा इङ्गं शिं तारिषत् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् भवानी शङ्करस्वामी देवताभ्यो नमः दध्नेन स्नपयामि शुक्रमसिं ज्योतिरसिं तेजोऽसि देवो वस्तवितोत्मना त्वा चित्रेण वसो सूर्यस्य रश्मिः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् भवानी शङ्करस्वामी देवताभ्यो नमः आज्येन स्नपयामि आज्य स्नानारुतायते मधुक्षरन्ते सिन्धवः मध्वीर्न सन्तौषधे मधुनक्तमुषोषजे मधुमत्पार्थिकं रजः मधुर्द्योरस्तनः पिता मधुमानो वनस्पति मधुमान्यमस्तु सूर्य मध्वीर्गावो बन्धुना ओम श्री भवानी शंकर स्वामी मधुनेन स्नापयामि मधुस्नानानन्तरं शुद्धोदक स्नानं समर्पयामि चण्डीश्वराय नमः इति स्वरनिर्माल्यं विसृज्य या च पुष्पिणीं बृहस्पते प्रसुस्तानो मुञ्चङ्गतमसः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि स्वदिव्याय जन्मने सादरिन्द्राय सुविदनाम्ने सादरविद्राय मरणाय वायवे बृहस्पते मधुमांग्य मदाभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् भवानी शंकर स्वामी देवताभ्यो नमः सत्करेण स्नापयामि नमः कामाक्षे नमः कामिन्ये नमः कान्ताय नमः कामदे नमः कलांसिन्ये नमः सा लज्जाय नमः कुलजाय नमः प्राज्ञे नमः प्रभाय नमः मदन सुंदरे नमः वागीश्वरे नमः विशालाक्षे नमः सुमंगले नमः काले नमः ऐश्वर्ये नमः चण्डे नमः भैरवे नमः भुलेश्वर नित्य नमः सानंद विवाह नमः सत्यज्ञान नमः तमोपाय नमः महेश्वर प्रियंकरे नमः महा त्रिपुर सुंदर नमः दुर्गा परमेश्वर्ये नमः शंभवे नमः ओम नमः शिवाय ओम पिनाकिने नमः ओम नमः शिवाय ओम शशिशेखराय नमः ओम नमः शिवाय ओम वामदेवाय नमः ओम नमः शिवाय ओम विरूपाक्षाय नमः ओम नमः शिवाय ओम कपद्दिने नमः ओम नमः शिवाय ओम लीललोहिताय नमः ओम नमः शिवाय ओम शंकराय नमः ओम नमः शिवाय ओम शूलपाणिये नमः ओम नमः शिवाय ओम विष्णुवल्लभाय नमः ओम नमः शिवाय ओम कट्वांगिने नमः ओम नमः शिवाय विष्टाय नमः ओम नमः शिवाय ओम अंबिकानाथाय नमः ओम नमः शिवाय ओम श्रीकंठाय नमः ओम नमः शिवाय चारु चामर शास्त्र श्री
శారదా పరివిజిత చంద్రికా ధవలాకార చక్రవాకా నివస్తని చాపీకృత మహామేరు చాపబాణ లసత్కర చక్రవాల ద్రిలయ చక్రవాక ప్రియంకరి చక్రదాన రథచ్చైవ చక్రరాజానికేతన చారుహాస ముఖచ్చైవ చారుచంద్రాకలాధర చితక్తి చిద్గనచ్చైవ చింతాశోక వివర్జిత చిత్రాంబర చిత్రవేష చిత్రకృత్య చితాకృతి ఓం త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఊర్వారువిమందనాం మృత్యోర్ముక్షేమామృత స్వాహా మృత్యుంజయాయ ధన్వా ఓం త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఊర్వారువిమందనాం మృత్యోర్ముక్షేమామృత స్వాహా మృత్యుంజయాయ ధన్వా ఓం త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఊర్వారువిమందనాం మృత్యోర్ముక్షేమామృత స్వాహా మృత్యుంజయాయ ధన్వా ఓం త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఊర్వారువిమందనాం మృత్యోర్ముక్షేమామృత స్వాహా మృత్యుంజయాయ ధన్వా ఓం త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఊర్వారువిమందనాం మృత్యోర్ముక్షేమామృత స్వాహా మృత్యుంజయాయ ధన్వా ఓం త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఊర్వారువిమందనాం మృత్యోర్ముక్షేమామృత స్వాహా మృత్యుంజయాయ ధన్వా ఓం కల్పేన్ ముఖం కావరపాదం దశాంగం గుగ్గులం దుగం సుప్లాష్టమిత్తం దుగమృతం భవానీ శంకర స్వామి దేవత బాహో రాజన్యాకృతావృతోద్భాగ్యం సుద్రసాధ్యం ఓం శ్రీ భవానీ శంకర స్వామి నిర్మ సాక్షాత్ దీపం దర్శయామి వేదామేకం బ్రహ్మాంతమాదిత్యవర్ణం